नमस्कारः। श्रूयते खलु भगिनि? यस् भगिनि। अस्तु, धन्यवादः। आरम्भं कुर्मः। गजाननं पद्मार्कं गजाननं महागणेशम् एकदन्तं भक्तानां एकदन्तम् उपास्महे। 23 श्लोकाः अस्माभिः पठिताः अधीताः। तस्य विवरणं च ज्ञातमिति भावयामि। अद्य अग्रिमश्लोकं पश्यामः। 23 श्लोकः आसीत् कोटिभारः समर्थानाम् इति। अग्रिमश्लोकं प्रति गच्छामः। अद्य 24तमः श्लोकः। कोऽर्थपुत्रेण जातेन यो न विद्वान् न भक्तिमान् काणेन चक्षुषा किं वा चक्षुः पीडैव केवलम्। कोऽर्थः पुत्रेण जातेन यो न विद्वान् न भक्तिमान् काणेन चक्षुषा किं वा चक्षुः पीडा एव केवलम्। पीडा एव पीडैव संधि वृद्धि संधि पीडा एव पीडैव पदविभागः क्षम्यताम् अत्र अस्ति। कः अर्थः पुत्रेण जातेन यः न विद्वान् न भक्तिमान् काणेन चक्षुषा किं वा चक्षुः पीडा एव केवलम्। को अर्थः कोऽर्थः पूर्वरूपसन्धिः पुत्रेण जातेन अत्र सर्वं पदविभागः कृतः एव अस्ति। पीडा एव पीडैव इति वृद्धिसन्धिः एवं पदविभागः। कः अर्थः पुत्रेण जातेन यः न विद्वान् न भक्तिमान् काणेन चक्षुषा किं वा चक्षुः पीडा एव केवलम् इति पदविभागः। कठिनपदार्थः अस्ति। काणः इत्युक्ते अन्धः इत्यर्थः। वस्तुतः काणः इत्युक्ते अन्धत्वम् अस्माकं नेत्रद्वयम् अस्ति, परन्तु काणः इत्युक्ते एकेन नेत्रेण सः अन्धः। नाम एकेन नेत्रेण द्रष्टुं शक्नोति, एकं नेत्रं तस्य सम्यक् नास्ति, न दृश्यते, सः काणः इत्युच्यते। एकेन चक्षुषा अन्धः इति तस्यैव काणः इति एवं सिद्धान्तकौमुद्यां तत् पदम् आगच्छति काणः इति। अतः नेत्रद्वयमपि नास्ति चेत् अन्धः इत्यपि वक्तुं शक्यते इत्येव वदामः। किन्तु अत्र काणः इत्यस्य वैशिष्ट्यम् एकं नेत्रं तथा अस्ति तस्य, तेन सः द्रष्टुं न शक्नोति काणः। चक्षुः नेत्रं नयनम् अक्षि इत्यादि। चक्षुः इति नपुंसकलिङ्गम्। अस्तु, अन्वयः। यः न विद्वान्, अत्र श्लोके अत्र अस्ति यः यः सः, एतत् सर्वं युगलपदं। ह्यः अपि मया उक्तं यत् तत् यदा तदा यथा तथा यदि तर्हि यत्र तत्र यः सः या सा इत्यादि। एवं यः न विद्वान् न भक्तिमान् च अस्ति इत्यर्थः। अत्र नास्ति, श्लोके अस्ति तादृशेण इत्यर्थः। पुत्रेण जातेन कः अर्थः? यः न विद्वान् न भक्तिमान् च अस्ति तादृशेण इत्यर्थः। अत्र नास्ति तद्। पुत्रेण जातेन कः अर्थः अथवा जातेन पुत्रेण इत्यपि वक्तुं शक्यते। कः अर्थः इति एकं वाक्यं। किं वा काणेन चक्षुषा, काणेन चक्षुषा किम् इति अस्ति श्लोके। किं काणेन चक्षुषा अथवा काणेन चक्षुषा किम् इति एकं वाक्यं। ततः चक्षुः केवलं पीडा एव। ततः इति नास्ति अत्र, अत्र अस्ति योजनम् अभवत्, तद् ब्राकेट् मध्ये स्थापनीयम्। ततः अतः चक्षुः
पीडा एव केवलं पीडा एव भवति। येन नेत्रेण सः द्रष्टुं न शक्नोति स तु पीडा एव, किमपि प्रयोजनं नास्ति इति तात्पर्यम्। अस्तु, पुनरपि पश्यामः। यः न विद्वान्, एकः पुत्रः अस्ति, पुत्रः जातः, सः युवा जातः, बालः युवः अस्ति। बाल्ये विद्याभ्यासः करणीयः, अनन्तरं किमपि कार्यं करणीयम्, एवं तस्य ब्रह्मचर्य, गार्हस्थ्य इत्यादि तस्य अवस्थाः अग्रे गच्छन्ति। यः न विद्वान्, न विद्वान् इत्युक्ते तस्य विद्वत्ता नास्ति, बुद्धिमत्ता नास्ति, बहून् विषयान् न अधीतवान्, विद्याविहीनः, विद्याविहीन पशुः इत्युच्यते। विद्यानामनरस्य रूपमधिकम् इति श्लोके। यः न विद्वान्, तस्य विद्वत्ता नास्ति, बुद्धिमत्ता नास्ति, मतिहीनः सः। अपि च भक्तिमान्, श्रद्धा नास्ति इत्यर्थः। भक्तिमान् इत्युक्ते अत्र दैवे भक्तिः इत्येव अर्थः न, सर्वत्र भक्तिः अपेक्षिता। एवं ज्येष्ठेषु आदरः, गौरवं, दैवे भक्तिः अस्य अस्ति इति भक्तिमान् सः। भक्तिमान् च यः नास्ति, तादृशेन पुत्रेण जातेन किं प्रयोजनम् इत्यर्थः। कः अर्थः इत्युक्ते अत्र किं मीनिङ्ग् इति न, अर्थः इत्युक्ते तथा अत्र प्रयोजनम् इत्यर्थे अयं प्रयोगः। कः अर्थः इत्युक्ते किं प्रयोजनं, किमपि प्रयोजनं नास्ति तादृशेन पुत्रेण। किं, यः विद्वान् नास्ति, यः भक्तिमान् नास्ति, भक्तिः नास्ति तस्य, तादृशपुत्रः जायते चेत् किं प्रयोजनं, पुत्रेण जातेन कः अर्थः इत्युक्ते किं प्रयोजनं, प्रयोजनम् इत्यर्थे अर्थ इति प्रयोगः। यथा वयं किमर्थं गच्छति इति पृच्छामः, किमर्थं वैद्यालयं गच्छति, किमर्थं विद्यालयं गच्छति, अध्ययनार्थं विद्यालयं गच्छामि, चिकित्सार्थम्, अर्थम् इति, तदर्थं, तन्निमित्तम् इति, नाम तत् प्रयोजनम् उद्दिश्य इत्यर्थः। अतः अत्र प्रयोजनम् इत्यर्थे अर्थः इति प्रयोगः। एतादृशेन पुत्रेण जातेन कः अर्थः इत्युक्ते किं प्रयोजनं, न किमपि प्रयोजनम् इति। तस्य एक उदाहरणं दीयते, दृष्टान्तः इत्यपि उच्यते, उदाहरणं दीयते। किमिति, किं वा काणेन चक्षुषा, चक्षुः अस्ति, नेत्रम् अत्र अस्ति नेत्रं, किन्तु तद् नेत्रेण द्रष्टुं न शक्यते। अस्माकं यथा पञ्चेन्द्रियेषु एकम् अन्यतमम्, अत्यन्तम् अमूल्यम् अस्माकं नेत्रद्वयम्, अन्यथा वयं प्रपञ्चं द्रष्टुमेव न शक्नुमः। तथा परन्तु अस्य कस्यचित् व्यक्तेः एकं नेत्रं न दृश्यते, सः काणः। किं वा काणेन चक्षुषा, काणेन नेत्रेण, चक्षुषा इत्युक्ते तृतीया विभक्ति एकवचनं, चक्षुषा इति, काणेन चक्षुषा। काणेन चक्षुषा किं प्रयोजनं, तत् नेत्रं द्रष्टुं न शक्नोति, न किमपि प्रयोजनं, केवलं कदाचित् पीडा एव स्यादपि, तत्र न स्यादपि, किन्तु तेन किमपि प्रयोजनं नास्ति। अतः चक्षुः केवलं पीडा एव, तेन प्रयोजनं नास्ति। तथैव यः विद्वान् नास्ति, भक्तिमान् नास्ति, ततः तस्य तेन पुत्रेण किमपि प्रयोजनं नास्ति। कदाचित् अनर्थं कुर्वन् सः पीडामेव जनयेत् इति तात्पर्यम्। न जानाति, विद्वत् नास्ति, भक्तिः नास्ति, गौरवं नास्ति, किमपि कुर्यात् सः। समाजेपि वयं पश्यामः, विद्याविहीनानां तत्र मारणं वा ताडनं वा किमपि प्रचलति एवम्। अतः तेन पीडा एव भवति, गृहजनानाम्, अन्येषां वा समाजे विद्यमानानां पीडा एव भवति, न तु प्रयोजनम् इति भावः। पूर्तः पुत्रेण जातेन यो न विद्वान् न भक्तिमान्, काणेन चक्षुषा किं वा चक्षुः पीडैव केवलम्। यः विद्वान् नास्ति, यः भक्तिमान्, विद्वान् भक्तिमान् इति एतत् प्रथमा विभक्तिः एकवचनं, विद्वान्, विद्वांसौ, विद्वांसः,
सकारान्तः पुल्लिङ्गः विद्वस् शब्दः विद्वान् विद्वांसौ विद्वांसः विद्वांसः इत्युक्ते अतः बहुवचनं तद् एवम् अकारान्तपुल्लिङ्गः न विद्वांसः विद्वांसौ विद्वांसाः इति न विद्वत् शब्दः विद्वान् विद्वांसौ विद्वांसः इति भवति सकारान्तः विद्वस् शब्दः प्रथमा विभक्ति एकवचनं भक्तिमानपि प्रथमा विभक्तिः एकवचनं काणेन तृतीया विभक्तिः चक्षुः चक्षुषी चक्षूंषि इति नपुंसकलिङ्गं तृतीया विभक्तिः एकवचनं नेत्रस्य पर्यायपदं चक्षुः नेत्रं नयनम् अक्षि अक्षि अक्षिणी अक्षीणि इति एवम् अत्र अर्थः लिखितः अस्ति एवं यः विद्वान् नास्ति यः भक्तिमान् नास्ति यस्य गौरवं नास्ति तादृशेन पुत्रेण जातेन किं प्रयोजनं न किमपि प्रयोजनं किं प्रयोजनं नास्ति यथा काणेन चक्षुषा किं काणेन चक्षुषा येन नेत्रेण द्रष्टुं न शक्यते तादृश नेत्रेण किं प्रयोजनम् अतः चक्षुः केवलं पीडा एव भवति ततः किमपि प्रयोजनं नास्ति इति तात्पर्यम् पुनरपि भावार्थं पठामः यः पुत्रः विद्यायुक्तः भक्तियुक्तः वा न भवति तादृशात् पुत्रात् किं प्रयोजनं न किमपि प्रयोजनं नास्ति दृष्टिशक्तिहीनं नेत्रं किमपि प्रयोजनं न साधयति अतः नेत्रपीडा एव भवति इति अस्य भावार्थः चक्षुः पीडा एव केवलम् इति अग्रिम श्लोकं प्रति गच्छामः कक्कालक्कानि मित्राणि को देशः कौ व्ययागमौ कस्याहं का च मे शक्तिः इति चिन्त्यं मुहुर्मुहुः कः कालः कानि मित्राणि कः देशः कौ व्ययागमौ कस्य अहं कस्याहम् इत्यस्य कस्य अहं संधिः कस्याहं सवर्णदीर्घसन्धिः कस्य अहं का च मे शक्तिः इति चिन्त्यं मुहुः मुहुर्मुहुः विसर्गसन्धिः पुनरपि कः कालः कानि मित्राणि कः देशः कौ व्ययागमौ अत्र पदद्वयम् अस्ति व्ययः आगमः अतः द्विवचनं तदर्थम् अत्र कौ कः कौ व्ययागमौ कस्य अहं का च मे शक्तिः इति संधिः शक्तिः इति चिन्त्यं मुहुर्मुहुः इति विसर्गसन्धिः शक्तिः इति शक्तिरिति सर्गसन्धिः पदविभागः कृतः एव अस्ति अत्र शक्तिः कस्य अहम् इत्यत्र पदविभागः शक्तिः इति इत्यत्र पदविभागः मुहुः पुनः पुनः इत्यर्थः मुहुर्मुहुः इत्युक्ते पुनः पुनः चिन्त्यं चिन्तनीयं सर्वधातूनामपि भवति तद् चिन्त्यं देयं ज्ञेयं पेयम् इति सामान्यतः वयं पेयम् इत्युक्ते किमपि ज्यूस् अथवा काफी अत्र आपणानां पुरतः एकं फलकं स्थापयन्ति बोर्ड् पेय शीतल पेय लभ्यते इति तत्र पेयम् परन्तु अत्र पेयम् इत्युक्ते पातव्यम् इत्यर्थः तथा तत्र वस्तु दृष्ट्या ते वदन्ति परन्तु पेयं चिन्त्यं ज्ञेयं देयं नेयम् इत्येतत् सर्वमपि एवमर्थः नेतव्यं गातव्यं दातव्यम् इत्यर्थः अत्र चिन्त्यं चिन्तनीयं येषां सन्देहाः भवन्ति धीरज मदन हस्तम् उत्तोलितवान् कृपया एतद् सन्देहं रक्षन्तु अन्ते पाठस्य अन्ते वयं चिन्तनं करिष्यामः अत्र इदानीं मया उक्तं ज्ञेयम् इति तदर्थं विशेष प्रत्ययः वा अथवा एतद् अत्र विस्तरेण न उच्यते
एतद् आरम्भिकस्तरे एव अस्ति एषा कक्ष्या। अतः सामान्यतः चिन्तनम् अस्यां कक्षायां क्रियते। अन्वयः। कः कालः, अत्र पदविभागः कृतः। कः कालः, कानि मित्राणि, कः देशः, कौ व्ययागमौ, का च मे शक्तिः इति मुहुः मुहुः चिन्त्यम्। पुनः पुनः चिन्तनं कर्तव्यम् अथवा करणीयम्। कः कालः, अत्र कठिनपदार्थे मुहुर्मुहुः पुनः पुनः चिन्त्यं चिन्तनीयं। देशः प्रदेशः। ह्यः अपि उक्तं देशः इत्युक्ते भारतदेशः अमेरिकादेशः इति न, देशः इत्युक्ते तत् स्थानं, प्रदेशः इति अर्थः। कः कालः, सर्वेणापि जनेन अथवा अस्माभिः सर्वैः अपि जनैः एतत् सर्वं सदा चिन्तनं कर्तव्यं। किमिति, कः कालः, इदानीं सदा वदामः यत्किमपि कार्यं कर्तव्यं चेत् देशकालादिकं विचिन्त्य करणीयम् इति। यत्र कुत्रापि किं मरणं यत्र जातम् अथवा कस्मिंश्चित् गृहे किं मरणं, तत्र गत्वा वयं किमपि शुभवार्तां, विवाहवार्ताम् अथवा विवाहस्य आमन्त्रणं दातुं न गच्छामः। अतः देशकालं विचिन्त्य सम्भाषणं कर्तव्यं, व्यवहरणीयम् इति चिन्तयामः खलु, तदर्थम् अस्ति एतत्। कः कालः इत्युक्ते, कालः इत्युक्ते इदानीं सामान्य इदानीं तु आधुनिककालः अस्ति, अतः जनाः यदा कदापि स्नानमपि कुर्वन्ति। अन्यथा सामान्यतः प्रातः उत्थाय स्नानम् इति कश्चन समयः भवति, सर्वस्यापि एकः कालः। मध्यरात्रे वयं भोजनं न कुर्यामः इति। इदानीम् आधुनिककालः, कदाचित् मध्यरात्रेपि भोजनं कुर्युः। एवं कः कालः, कः समयः इति। कानि मित्राणि, मम कानि मित्राणि सन्ति, एते शत्रवः वा, मित्राणि वा, हितैषिणः वा, अथवा मित्राणीव व्यवहरन्तः शत्रवः सन्ति वा इति एवं चिन्तनं कर्तव्यं। कः देशः, कस्मिन् देशे प्रदेशे कार्यं करणीयम् अथवा कुत्र स्थातव्यं, यत्किमपि भवितुमर्हति। अत्र कथमपि वयं अस्य व्याख्यानं कर्तुं शक्नुमः। कः देशः, कौ व्ययागमौ, अत्र भावार्थे अग्रे आगच्छति। व्ययः, आगमः। आगमः इत्युक्ते आयः। मम किं वदामः, प्राफिट् लास् इति कथ्यते खलु, तत्र इन्कम् मध्ये इद व्ययः। व्ययः, आगमः। मम व्ययः कियान् भवति, आयः कियदस्ति, कथं मया जीवनं करणीयं, कस्य अहं, का च मे शक्तिः। अत्र अस्य अहम् इति किञ्चित् त्यक्तम् अभवत्। अन्वये कस्य अहम् इति किञ्चित् योजनीयमस्ति। मे शक्तिः का, मम कियती शक्तिः अस्ति। उदाहरणार्थं चिन्तयामः, मम समीपे स्वल्पं धनमस्ति, अहं कथं मम लग्जुरी जीवनं करोमि वा अथवा सामान्यजीवनं करोमि वा। मम आय अनुगुणं, मम इन्कम् अनुगुणं, तदनुगुणं मम जीवनशैली भवेत्। मम कियती शक्तिः अस्ति, यत् केवलं जीवनशैली विषये उक्तम्, इतोपि भिन्नभिन्नरीत्यापि वक्तुं शक्नुमः। कियती शक्तिः इति मुहुर्मुहुः चिन्त्यं, पुनः पुनः चिन्तनं कर्तव्यम्। अत्र भावार्थे पठामः। कार्यसाधनाय कः कालः, समयः योग्यः इति वारं वारं चिन्तनं कर्तव्यम्। वारं वारम् इत्युक्ते पुनः पुनः मुहुर्मुहुः, वारं वारं, बार् बार् इति वदामः खलु, पुनः तथा यत्किमपि कार्यं साधनीयमस्ति, तदर्थं योग्यः कालः कः इति पुनः पुनः चिन्तनं कर्तव्यं। कः कालः, मित्राणि कानि, वास्तविकतया मित्राणि कानि इति आलोचनीयम्। अस्माकं सर्वेषामपि अनुभवपथे आगच्छति, वयं सर्वेपि अनुभवामः। कदाचित् मित्राणि इव व्यवहरन्ति, शत्रवः पृष्ठतः शत्रवः एव भवन्ति। अतः वस्तुतः वास्तविकतया कानि मित्राणि, के अस्माकं हितम् आचरन्ति, हितैषिणः के सन्ति इति आलोचनं कर्तव्यं, चिन्तनं कर्तव्यम् इति। समुचितं स्थानं किम् इत्यपि आलोचनीयम्। अत्र किमर्थमिति न लिखितं, किमर्थम् इत्युक्ते अत्र समुचितं स्थानम्, अत्र कः देशः इत्युक्तम्। उदाहरणार्थं तत्र बहून् विषयान् वयं वक्तुं शक्नुमः।
गृहे काचित् पूजा करणीया अस्ति अथवा गृहे कर्तुं न शक्नुमः, कुत्र अन्यत्र करणीयं, कुत्र योग्यं स्थानमस्ति, मन्दिरे करणीयं वा अन्यत् कुत्रापि कल्याणमण्डपे करणीयम्, एवं चिन्तनं कर्तव्यं। किं स्थानम्, उचितं स्थानं, योग्यं स्थानं किम्, उचितम् इत्युक्ते योग्यम्। अस्माकं सामान्यतः प्रादेशिकभाषायां लोकल् लाङ्ग्वेज् मध्ये उचितम् इत्युक्ते फ्री इति अर्थः भवति। फ्री तत्र तस्य मूल्यं नास्ति इति, उचितम् इति। किन्तु संस्कृते उचितम् इत्युक्ते योग्यम् इत्यर्थः। फ्री क्लासेस् इति वदन्ति खलु, तत्र उचितं कक्ष्या इति न भवति, तत्र निःशुल्कम् इति वक्तव्यं भवति अस्माभिः। फ्री इत्यस्य समुचितम् इत्युक्ते सम् इति उपसर्गः, उचितम् इत्युक्ते योग्यम्, एतत् न उचितम्, एतत् न योग्यम् इति। समुचितं स्थानं किम् इति आलोचनीयं। कः देशः। व्ययागमौ कौ, व्ययः कः, आगमः, आगमः इत्युक्ते आयः कः इति मन्तव्यं, ज्ञातव्यं, विमर्शः करणीयः, चिन्तनीयम् इत्यर्थः। कार्यसम्पादनाय मम कियती शक्तिः, कार्यसम्पादनाय मम कियती शक्तिः इति अत्र कस्य अहम् इत्युक्ते अहं इदानीं भवदीयः, तदीयः, मदीयः इति एवं वदामः। अहं कुत्र सम्बद्धः इति वक्तुं शक्यते, अत्र न लिखितं तद्, अत्र वाक्ये नास्ति कस्याहम् इति, कुत्र सम्बद्धः इति एवं वक्तुं शक्यते। एतदेकं प्रायः विस्मृतम् अत्र लेखितुं, कस्याः। का च मे शक्तिः, कार्यसम्पादनाय मम कियती शक्तिः अस्ति इति विचारणीयम्। अहम् एतावत् कर्तुं शक्नोमि वा इति विचारणं करणीयं, चिन्तनं कर्तव्यम् इति। एते विषयाः पुनः पुनः विमृष्टव्याः। अत्र उपरि उक्ताः सर्वे विषयाः पुनः पुनः चिन्तनीयाः, पुनः पुनः विमृष्टव्याः। एवं करोमि चेत् साधकं बाधकम् इति वदामः। एवं किं भवेत्, तत्र ऋणात्मकं धनात्मकम् इति वदामः चिन्तनं, भावात्मकम् अभावात्मकम् इति वदामः। तथा किं साधयितुं शक्यते, एवं चेत् हानिः भवति वा, लाभः भवति वा, एतत् सर्वमपि पुनः पुनः चिन्तनं कर्तव्यम् इति भावार्थः। शक्तिः इति स्त्रीलिङ्गमस्ति, अन्यत् सर्वं सरलानि एव सन्ति पदानि। मुहुर्मुहुः अव्ययम्, पुनः पुनः। इदानीम् अग्रिमश्लोकं प्रति गच्छामः। क्वचित् दृष्टः क्वचित् तुष्टो, दृष्टस्तुष्टक्षणे क्षणे, अव्यवस्थितचित्तस्य प्रसादोऽपि भयङ्करः। अतीव सुन्दरः श्लोकः। क्वचित् रुष्टः, क्वचित् दृष्टः इति अस्ति पदविभागः। क्वचित् रुष्टः, क्वचित् तुष्टः। रुष्टस्तुष्टः क्षणे क्षणे, रुष्टः तुष्टः क्षणे क्षणे, अव्यवस्थितचित्तस्य प्रसादः अपि भयङ्करः। प्रसादो अपि इति सन्धिः, रूपसन्धिः। अव्यवस्थितचित्तस्य एकं पदम्, अव्यवस्थितचित्तस्य, अत्र एवं पदविभागः दर्शितः। अव्यवस्थितचित्तस्य इति ज्ञानार्थं केवलं, परन्तु एकं पदम्। अव्यवस्थितचित्तस्य प्रसादो अपि भयङ्करः। अव्यवस्थितचित्तस्य प्रसादः अपि भयङ्करः। प्रसादः इत्युक्ते अत्र कठिनपदार्थाः सन्ति, एकवारं परिशील्यतां, पश्यन्तु। रुष्टः इत्युक्ते कुपितः, रुष्टः। तुष्टः इत्युक्ते सन्तुष्टः। चित्तम् इत्युक्ते मनः। अव्यवस्थितचित्तस्य, चित्तं मनः। प्रसादः इत्युक्ते अनुग्रहः। प्रसादः इत्युक्ते एतदपि भवति अस्माकं देवस्थाने, मन्दिरे किञ्चित् प्रसादं यच्छन्ति। तद् कुङ्कुममपि भवितुमर्हति, पुष्पमपि भवितुमर्हति, अथवा किमपि खाद्यं भवति। एवं पर्णपात्रे दीयते, अतः सोऽपि प्रसादः। किन्तु प्रसादः इत्युक्ते दैवानुग्रहः, देवप्रसादः इति एवम् अर्थः। भयङ्करः
भयजनकः, भयं करोति भयजनकः इति कठिनपदार्थाः। क्वचित् रुष्टः, क्वचित् तुष्टः, रुष्टः तुष्टः क्षणे क्षणे अव्यवस्थितचित्तस्य प्रसादः अपि भयङ्करः। पदविभागः अस्ति क्वचित् रुष्टः, क्वचित् तुष्टः, रुष्टः तुष्टः क्षणे क्षणे, क्षणे क्षणे इत्युक्ते प्रतिक्षणं, दिने दिने इत्युक्ते प्रतिदिनम्, एवम् अव्यवस्थितचित्तस्य प्रसादः अपि भयङ्करः। कश्चन अस्ति, कश्चन जनः, सः कदाचित् कुपितः भवति, कदाचित् सन्तुष्टः भवति। क्षणे क्षणे तस्य चिन्तनं चित्तं तस्य मनः परिवर्तते। कदाचित् सन्तोषेण तिष्ठति, कदाचित् कोपेन तिष्ठति। अतः तेन सह कथं सम्भाषणं करणीयमित्येव न ज्ञायते। कस्मिन् क्षणे एषः कुपितः भवति वा, कोपेन किं वदति वा, यतः तस्य चित्तं तस्य मनः व्यवस्थितं नास्ति, बैलेन्स् नास्ति, बहु अव्यवस्थितम् अस्ति। सामान्यतः एवं चित्तं मनः अव्यवस्थितम् अस्ति चेत् तस्य मानसिकरोगः इति वयं गणयामः। इति सर्वे कदाचित् चिकित्सालयं प्रविशन्ति अथवा केचन औषधं स्वीकुर्वन्ति मनसः नियन्त्रणार्थम्। एवं अव्यवस्थितचित्तस्य, अव्यवस्थितं चित्तं यस्य अस्ति तस्य, तादृशजनस्य व्यवस्थितं नास्ति, समरीत्या नास्ति, तस्य नार्मल् रीत्या नास्ति तस्य मनः, तादृशस्य जनस्य अव्यवस्थितचित्तस्य प्रसादः अपि, यदि कदाचित् सः अनुग्रहः भवति, प्रसन्नः भवति, सन्तोषेण किञ्चित् किमपि वक्तुम् आगच्छति, तदपि भयमेव जनयति। किमर्थम् इत्युक्ते सः अव्यवस्थितचित्तः, कस्मिन् क्षणे कदा कुपितः भवति, किं करोति, ताडयति वा मारयति वा, किं करोति इति न ज्ञायते। अतः तस्य अनुग्रहः अपि, तस्य प्रसन्नता अपि भयं जनयति, अस्माकं भयङ्करः, भयं भीतिं जनयति। यतः क्वचित् रुष्टः, क्वचित् इत्युक्ते कदाचित् इत्यर्थः। क्वचित्, वस्तुतः क्व इत्युक्ते कुत्रचित्, कुत्र इत्यपि अर्थः भवति। रघुवंशेऽपि आगच्छति क्व, कुत्र इति वक्तुं क्व इति, किन्तु क्वचित् इत्युक्ते अत्र कदाचित्, समटैम्स् इति वदामः। कदाचित् रुष्टः भवति, कस्मिंश्चित् समये कुपितः भवति, कदाचित् सन्तुष्टः भवति, क्षणे क्षणे प्रतिक्षणं तस्य परिवर्तते, कदाचित् रुष्टः भवति, कदाचित् तुष्टः भवति, सन्तुष्टः भवति। एतादृशस्य अव्यवस्थितचित्तस्य, यस्य चित्तं व्यवस्थितं नास्ति, यस्य मनः सम्यक् नास्ति, नियन्त्रणे नास्ति, तस्य प्रसादः अपि, अनुग्रहः अपि, प्रसन्नता अपि भयङ्करः, भीतिं जनयति इति अस्य श्लोकस्य तात्पर्यम्। क्वचित् रुष्टः, कश्चन इत्यर्थः, क्वचित् तुष्टः, क्षणे क्षणे रुष्टः तुष्टः भवति। अत्र नास्ति क्रियापदम्, अस्माभिः अत्र स्थापनीयम्, अध्याहारः। तस्य अव्यवस्थितचित्तस्य जनस्य प्रसादः अपि भयङ्करः भवति, तस्य अनुग्रहः अपि भयङ्करः भवति। तस्य समीपे गन्तुं वयं भीतिम् अनुभवामः, अथवा तेन सह वार्तालापं कर्तुमपि भयम् अनुभवामः, कदा किं वदेत् इति। अतः एतादृशस्य प्रसादः अपि भयङ्करः, भीतिं जनयति। अस्य भावार्थः कश्चन, कोऽपि जनः कदाचित्, कदाचित् इत्युक्ते एतद् भवन्तः जानन्ति इति चिन्तयामि। कदा इति स्पष्टता न भवति, तदा वयं चित् प्रयोगं कुर्मः, कदाचित् इति भवति। कदाचित्, कुत्रचित्, कस्मिंश्चित्, कुतश्चित्, कुतः इति न जानीमः, कुतश्चित्, एवं चित् प्रयोगः भवति अस्पष्टतार्थे। कदाचित् कुपितः भवति, पुनः कदाचित् सन्तुष्टः भवति। प्रतिक्षणं तदीयं मनः परिवर्तते। तदीयं मनः इत्युक्ते तस्य मनः, मनः नपुंसकलिङ्गं, मनः परिवर्तते। कस्मिन् क्षणे सः कथं तिष्ठति इति न ज्ञायते। तस्य मनः कस्मिन् क्षणे सः जनः कथं तिष्ठति, कदा सः सन्तोषेण तिष्ठति इति न ज्ञायते अस्माभिः। तस्य मनः स्थिरं न भवति, चञ्चलं भवति बहुधा। तादृशस्य
अव्यवस्थितचित्तयुक्तस्य जनस्य अनुग्रहः अपि कदाचित् भीतिं जनयति इति अस्य तात्पर्यम्। एवं मनः अत्र मनः एव कारणं तस्य एवं व्यवहरति सः जनः इत्युक्ते तस्य मनः एव तत्र कारणं भवति। मन एव मनुष्याणां कारणं बन्धमोक्षयोः इति। सर्वदापि अस्माकमपि कदाचित् दुःखं भवति, कदाचित् सन्तोषः भवति, वयमपि मनुष्याः। परन्तु चिन्तयामः, यदि सर्वदापि नेगेटिव् पासिटिव् उभयमपि स्वीकुर्मः समभावेन, तदा एतत् सर्वं न भवति एव खलु इति। एवं कथनं सरलं तत्त्वस्य, तस्य आचरणं कष्टमिति सर्वैः अनुभववेद्यम्। जानीमः वयं सर्वे। एवं मनः इति नपुंसकलिङ्गम् अत्र नास्ति, एवं तात्पर्ये लिखितमस्ति। मनः मनसि मनांसि, मनस् सकारान्त नपुंसकलिङ्गः मनः इति शब्दः। अत्र मनः इति एकः विनोदः कश्चन। कदाचित् अस्माकम् अध्यापकाः वदन्ति स्म, अतः तत् सर्वं मनसि स्मर्यते। मनसः विषये अस्ति। कदाचित् केचन छात्राः श्रुतवन्तः स्युः, मनः बहु विचित्रमस्ति, एवं कदा कथं भवति इति न ज्ञायते। वयम् अत्र उपविशामः, एवं छात्रान् पश्यामः, अत्र तु सर्वे इच्छया आगच्छन्ति, आन्लैन् मध्ये पठनार्थम् आगच्छन्ति। कदाचित् वयं विद्यालये पश्यामः, छात्रः अत्र उपविशति, किन्तु तस्य मनः कुत्रापि रमते बहिरेव। तत्र गतवान्, अत्र गतवान्, तत्र गत्वा केन सह वार्तालापं करोमि इति। एवं मनः तथा चञ्चलं भवति, सर्वत्र रमते इत्युक्ते क्रीडति। अतः तद्विषये कश्चन श्लोकः अस्ति, केन उक्तं, कुत्र अस्ति सः श्लोकः इति अन्वेष्टव्यम्। अहं सम्यक् न जानामि, परन्तु सः सुन्दरः श्लोकः, कदाचित् तद् मम बहु इष्टः भवति। तस्य विषये श्लोकः अस्ति। एतः मनः इति नपुंसकलिङ्गमस्ति, तदर्थम् एतं श्लोकं वदन्ती अस्मि। नपुंसकम् इति मत्वा, अत्रत्य सुभाषितसम्बद्धः न एषः विषयः, केवलं भाषार्थमेव अस्ति। नपुंसकम् इति मत्वा प्रियायै प्रेषितं मनः तत्तु तत्रैव रमते हताः पाणिनिना वयम् इति। अस्माकम् आचार्याः एतादृशश्लोकान् उक्त्वा अस्मान् हासयन्ति स्म, गम्भीर हासः भवति। एवं व्याकरणपाठनसमयेपि पठनसमयेपि वयं तत्र मोदामहे, अत्यन्तम् आनन्दम् अनुभवामः स्म। तादृश व्याकरणरीत्या एव तत्र किमपि जोक् भवति, विनोदः भवति। अवगतम् इति चिन्तयामि, तथापि एकवारं वदामि अहम्। अस्य श्लोकस्य अर्थः एवम् अस्ति। मनः इति नपुंसकलिङ्गपदं तत्। कश्चन किं कृतवान्, यः प्रियतमः प्रियतमा इति वयं लवर् इति वदामः, प्रियतमा इति। स प्रियतमः किं कृतवान्, मनः नपुंसकम् इति मत्वा, मनःशब्दः नपुंसकं खलु, पुल्लिङ्गं न, तद् पुल्लिङ्गं च डेञ्जर् अस्ति, हानिः भवति। अतः किं चिन्तितवान् सः, नपुंसकम् इति मत्वा, इति ज्ञात्वा प्रियायै प्रेषितं मनः, तस्य प्रियतमायै तदीयं मनः प्रेषितवान् सः। किन्तु सा मनः दुष्टमस्ति मनः, तत्तु तत्रैव रमते, प्रियायाः समीपमेव तिष्ठति एतदीयं मनः। हताः पाणिनिना वयं पाणिनिना हताः, कन्नडभाषायां हळागोद्वि इति एवं वदन्ति। हताः इत्युक्ते पाणिनिः वस्तुतः न निर्मितवान्, विद्यमानमेव वदति। तत्र नपुंसकलिङ्गं खलु मनः इति पदम्, अतः पाणिनिकारणतः अस्माकम् एवं कष्टम् अभवत् खलु इति तस्य श्लोकस्य तात्पर्यम्। नपुंसकमिति मत्वा प्रियायै प्रेषितं मनः तत्तु तत्रैव रमते, वापस् न आगच्छति मनः, प्रियायाः समीपमेव तिष्ठति, तत्तु तत्रैव रमते हताः पाणिनिना वयम् इति। अतः मनः इति नपुंसकलिङ्गम् इति वदामः, तदा अयं श्लोकः स्मर्यते। तदर्थं भवद्भिः सह मया शेर् कृतम्। अस्तु, एवं मनः
एतस्य अव्यवस्थितचित्तस्य चित्तम् इत्यपि नपुंसकलिङ्गम् अकारान्त-नपुंसकलिङ्गं मनः शब्दः सकारान्त-नपुंसकलिङ्गः मनः मनसि मनांसि इति अस्य तात्पर्यार्थः अपि दृष्टः अस्ति अस्माभिः। इदानीम् अग्रिमश्लोकं प्रति गच्छामः। अत्र प्रसादो अपि इति सन्धिः व्यवस्थितचित्तस्य षष्ठी। अग्रिमश्लोकः गुणैरुत्तमतां याति नोच्चैरासनसंस्थितः प्रासादशिखरस्थोऽपि काकः किं गरुडायते इति। गुणैः उत्तमतां याति, गुणैः उत्तमतां याति नोच्चैः आसनसंस्थितः, न उच्चैः आसनसंस्थितः। गुणैः उत्तमतां याति, गुणैः उत्तमतां गुणैरुत्तमतां पदच्छेदः याति न उच्चैः नोच्चैः इति गुणसन्धिः नोच्चैः आसनसंस्थितिः संस्थितः प्रासादशिखरस्थः अपि शिखरस्थो अपि सन्धिः पूर्वरूपसन्धिः काकः किं गरुडायते। पदविभागः अस्ति गुणैः उत्तमतां याति न उच्चैः आसनसंस्थितः प्रासादशिखरस्थः अपि किं काकः गरुडायते। अत्र काकस्य गरुडस्य च उल्लेखः अस्ति। कठिनपदार्थः अस्ति याति प्राप्नोति, संस्थितः उपविष्टः स्थितवान् अस्ति इत्यर्थः। प्रासादः राजभवनं, प्रासादः न प्रसादः, प्रासादः इति अस्ति राजभवनम्। एवम् अन्वयः गुणैः उत्तमतां याति न तु उच्चैः आसनसंस्थितः प्रासादशिखरस्थः काकः अपि गरुडायते किम् इति। पुनः वदामि गुणैः उत्तमतां याति कश्चन जनः अथवा वयं सर्वे मनुष्याः, सः उत्तमजनः इति कथं वयं भावयामः? कः मानदण्डः? पैरामीटर् इति वदामः किल, कः मानदण्डः? सः उत्तमः सज्जनः, बहु उत्तमः जनः इति सज्जनः इति कथं वयम् अवगच्छामः? तस्य गुणैः। गुणाः इत्युक्ते सर्वदापि सद्गुणाः इत्येव अर्थः। सः गुणवान् इत्युक्ते सद्गुणवान् इत्येव अर्थः, उत्तमगुणवान् इत्येव अर्थः। दुर्गुणः अस्ति चेत् सः गुणवान् इति न उच्यते तत्र। अतः गुणैः उत्तमतां याति, उत्तमत्वं प्राप्नोति, सद्गुणैः उत्तमैः गुणैः सः उत्तमत्वं प्राप्नोति, उत्तमत्वं प्राप्नोति जनः। न तु उच्चैः आसनसंस्थितः, उच्चैः इत्युक्ते उपरि भागे अथवा इदानीम् अधिकारी स्थाने एक ऑफिसर् भवति, एकम् उपरि महाराजः इव सिंहासने उपविशति चेत् सः गुणवान् न भवति। तस्य उत्तमगुणाः सन्ति चेत् सः उत्तमः भवति। अतः एव उक्तम् उच्चैः इत्युक्ते उपरि भागे इत्यर्थः। उपरि प्रदेशे आसने उपविष्टः चेत् उत्तमता न भवति, अतः उत्तमत्वं न भवति, सज्जनता न भवति। तस्य गुणैः एव सौजन्यं दृश्यते। यथा एकम् उदाहरणं, तदर्थं दृष्टान्तः। प्रासादशिखरस्थः एकं महाराजभवनमस्ति, तस्य शिखरमस्ति उपरि, तत्र उपविष्टः काकः, एकः काकः उपविष्टः अस्ति। सः किं गरुडः भवति? प्रासादस्य शिखरस्य उपरि उपविशति चेत् काकः गरुडः भविष्यति वा? गरुडायते किं? काकः अपि गरुडायते, गरुडः इव भवति इत्यस्य गरुडायते इति वदति। अतः काकः काकः एव, गरुडः गरुडः एव। प्रासादशिखरे उपवेशनमात्रेण सः गरुडः न भविष्यति। तथैव उच्चैः आसन, उपरितन आसने अथवा उन्नत आसने उपविशति चेत् सः सज्जनः वा गुणवान् वा न भवति। तस्य उत्तमैः गुणैः एव सः उत्तमत्वं प्राप्नोति इति
अस्य तात्पर्यं भावार्थं पुनः पश्यामः। कश्चित् जनः स्वस्य उत्तमैः गुणैः एव उत्तमः इति ख्यातिं प्राप्नोति। केनापि वक्तव्यं नास्ति सः सज्जनः उत्तमः इति, तस्य गुणान् पश्यामः चेदेव वयम् अवगन्तुं शक्नुमः। उन्नते आसने उपवेशनेन अथवा उन्नताधिकारं प्राप्य वा उत्तमतां न प्राप्नोति। सः सौजन्यम् अथवा सज्जनतां वा न प्राप्नोति। अत्र उदाहरणं राजभवनस्य शिखरे उपविष्टः काकः कदापि कदापि गरुडः भवितुं न अर्हति खलु। तस्य योग्यता नास्ति। गरुडः एव, काकः एव। अत एव ह्यः कश्चन श्लोकः मया श्रावितः। काककृष्णः पिककृष्णः को वेदः पिककाकयोः वसन्तकाले सम्प्राप्ते काकः पिकः इति। तथैव गरुडः एव, काकः एव, सज्जन एव, दुर्जनः एव। दुर्जनः उन्नताधिकारं प्राप्य महति आसने उपविशति चेत् सः सज्जनः न भविष्यति। स्वस्य उत्तमैः गुणैः एव सः सज्जनताम् उत्तमतां प्राप्नोति इति तात्पर्यम्। गुणैरुत्तमतां याति नोच्चैरासन संस्थितः न उच्चैः इति। नोच्चैः आसन संस्थितः, रासन इति न पठनीयं। न उच्चैः आसन संस्थितः प्रासाद शिखरस्थः अपि काकः किं गरुडायते। गुणैः उत्तमता इत्यत्र सन्धिः, सर्गसन्धिः। न इति उक्तं, न उच्चैः इति गुणसन्धिः। उच्चैः आसनसंस्थितः इति विसर्गसन्धिः। उच्चैरासनसंस्थितः। शिखरस्थः अपि शिखरस्थोऽपि इत्यत्र सन्धिः। एवम् अस्य भावार्थः दृष्टः। अग्रिमश्लोकं वयम् अग्रिमकक्षायां पठिष्यामः। तत्र कोऽपि विशेषः नास्ति इति चिन्तयामि, सर्वम् उक्तम्। अद्य 4 श्लोकाः पठिताः। इदानीम् अस्माकं प्रश्ननिमित्तं, सन्देहनिमित्तं समयः अस्ति। पूर्णिमा भगिनी वा? Could you show slide of 25, Bhavartha of 25? भवती संस्कृतेन वदतु भगिनी। प्रयत्नः करणीयः, नो चेत् अस्माकम् आङ्ग्लमेव अभ्यस्तं भवति। वयम् आङ्ग्ल जनात् आकृष्टाः। विम्रष्टव्याः इत्युक्ते पुनः कुत्र अस्ति? 25 वा? भावार्थः। विम्रष्टव्याः पुनः चिन्तनं करणीयं। विमर्शः इत्युक्ते विमर्श। एवं चेत् कथं भवति, एवं करोमि चेत् किं भवति, पुनः चिन्तनम् इत्येव विमर्शः इत्युक्ते। इदानीं पूर्व अस्मान् ग्रन्थान् पश्यामः खलु। शास्त्रग्रन्थाः भवन्ति। इदानीं साहित्यविषये भवतु अथवा व्याकरणविषये भवतु, एवं अथवा कालिदासस्य रघुवंशं भवति, एतत्तु काव्यं भवति। परन्तु शास्त्रग्रन्थेषु एवं जगन्नाथः इति बहु प्रसिद्धः। तथैव तत्र ध्वन्यालोकः अस्ति, आनन्दवर्धनः इति प्रसिद्धः। एवमेव व्याकरणे बहवः सन्ति। अपरः तस्य अनन्तरकाले कश्चन आगच्छति, सः तस्य विमर्शं करोति। सः एवम् उक्तवान्, तत्र एवं वक्तव्यमासीत्, तत्र एवं दोषः अस्ति इति। सिद्धान्तकौमुद्यामपि एवं सूत्रस्य, वार्तिकस्य, तत्र सूत्रे ये विषयाः न उक्ताः ते पुनः अत्र पुनः चिन्तनं कृत्वा पुनः योजयन्ति। तत्र अयं विषयः अत्र योजनीयः इति। एतादृशं विमर्शः इत्येव उच्यते। अग्रे अत्र बहूनाम् अवसरः भवतु। कृपया पार्वती वा किमस्ति?
महोदय मम व्ययः अस्ति किल तत्र व्यायः इत्युक्ते एक्सर्सैस् भवति व्ययः इत्युक्ते न किम् अर्थं व्यायामः भवति व्यायामः इति वदति किल व्यायामः तत्र व्ययागमौ इत्युक्ते व्ययः व्यव व्यव व्य व्य व्ययः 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 इति पदार्थः भवति तस्य अर्थं का भवति व्ययः इति व्ययः व्यय आगमौ इत्युक्ते आगमः इत्युक्ते आयः आयः न व्ययः इत्युक्ते कमिङ्ग् इति न अस्मिन् अर्थे अस्मिन् सन्दर्भे अस्मिन् श्लोके आगमः इत्युक्ते इन्कम् भवत्याः इदानीं सर्व एतद् आफीस् इत्यादिषु मार्च् मासे आडिट् भवति तदा अस्माकम् इन्कम् आयः व्ययः सर्वं दर्शनीयं प्रतिवर्षम् आडिट् भवति एवं आडिट् आफीस् तः जनाः आगत्य कुर्वन्ति तत्र बैलेन्स् शीट् भवति खलु व्ययः इत्युक्ते कः व्ययः इत्युक्ते खर्चु लास् ओके ओके अवगतम् व्ययः आगमः इत्युक्ते आगमनं कमिङ्ग् न इन्कम् तत्र आदाय इति उच्यते सः अर्थः कमाण्ड् एक्स्पेण्डिचर् किल आमाम् एक्स्पेण्डिचर् धन्यवादः धन्यवादः अनन्तरं नमो नमः भगिनी कृष्णमहोदय नमो नमः नमस्ते अत्र एव कस्य अहं किञ्चित् विस्तरेण वदितुं तद् किमपि किञ्चित् मया विस्मृतं तत्र पुनरपि अहम् एकवारं पश्यामि कदाचित् अग्रिमकक्षायाम् अहमेव स्मृत्वा वदिष्यामि इदानीं तद् प्रायः तत्र मम कुत्र भावार्थलेखने तद् किमपि त्यक्तम् अभवत् तत्र अन्वये नास्ति नागतम् अन्वये नास्ति भगिनी न स्थापितवती तत्र न सत्यं तद् इदानीमेव अहं पश्यन्ती अस्मि तद् अहं दृष्ट्वा अग्रिमकक्षायाम् अवश्यं वदिष्यामि मम अन्वयः कुत्र अस्ति इति अर्थं भवति वा अन्वयः कुत्र अस्ति इति अर्थं भवति वा न तत् चिन्तयामः महोदय तद् अहं दृष्ट्वा वदिष्यामि इदानीम् अन्ये प्रश्नं कुर्वन्तु सम्यक् भगिनी यतः धन्यवादः अत्र वयं तद् भवति वा एवं भवति वा इति चिन्तयन्तः भवामः चेत् अन्येषाम् अवसरः न भवति अहं दृष्ट्वा वदिष्यामि अग्रे सम्यक् धन्यवादः नमस्ते भगिनी नमस्ते महोदय मम प्रश्नः व्यवस्थितपदस्य पदविभागः कथं कुर्यामः तत्र वि अवस्थितः तत्र यण् सन्धिः भवति यथा वि इति उपसर्गः अस्ति व्यवस्थित इति तस्य इतोपि इत्युक्ते अग्रे प्रकृतिप्रत्ययार्थम् अन्यकक्षा गन्तव्या अस्त्र एतावदेव प्रौढकक्षायाम् अथवा पर्सनलि व्यक्तिगतरूपेण ओके मैडम ओके अस्तु अत्र अत्यन्त आरम्भकालीनाः भवन्ति अतः प्रत्ययः सूत्रं कः इत्यादि विषये अहमपि व्याकरणशास्त्रज्ञा न अहं साहित्यशास्त्रज्ञा अस्मि अतः तादृशम् एकैकस्य पदस्य प्रकृतिप्रत्ययविषये वयम् अत्र न चिन्तयामः एतस्यां कक्षायाम् अड्वान्स् कोर्सस् किमपि भवन्ति चेत् तत्र अटेण्ड् कुर्वन्ति चेत् सम्यक् भवति इति अहं चिन्तयामि धन्यवादः अन्यः यः न पृष्टवान् प्रश्नं ये न कृतवन्तः कृपया धन्यवादः नमस्ते आचार्य अन्तिमसूत्रे गरुडायते इति पदं दृश्यते तस्य सम्यक् अर्थः गरुडायते इति गरुडवत् इति अर्थः भवति वा अत्र गरुडायते आयते तत् एक प्रयोगः महोदय तत्रापि तदेव इदानीं विनयकृते यदुक्तं तदेव तथा तस्य विवरणम् अस्माभिः शास्त्रार्थदृष्ट्या गन्तव्यं च तदर्थम् अन्यकक्षा गरुडायते इत्यस्य पुनः कथं तत्र व्युत्पत्तिः इत्यादि अत्र अन्येषां कृते न आवश्यकं तदत्र मया व्याकरणं न अवगतं मया तद् कदाचित् व्यक्तिगतरूपेण पृच्छतु भवान् अस्तु
अस्तु आचार्य। धन्यवादः। अस्तु, हा, अन्यः अस्ति वा? नास्ति चेत् समापयामः। अद्य किञ्चित् निमेषद्वयपूर्वं समापयितुम् इच्छामि। भगिनी, अन्ये? You can end the class, Bhagini. No more. एवं वा? हा, क्षम्यताम्, अद्य किञ्चिदिव शीघ्रं निमेषद्वयम्। अहं तर्हि धन्यवादः सर्वेभ्यः। मिलामः पुनः One second, Bhagini. Bhagini. हा, ಯಾರೋ ರೈಸ್ ಹ್ಯಾಂಡ್ ಮಾಡಿದ್ರು. हा, ओके, हा, अस्तु, पृच्छतु। कृष्ण मम नाम कृष्णः। कृष्णमोहन किल? वास्तविकतया पदस्य अर्थ हा, किम्? वस्तुतः पञ्चविंशतिषु श्लोके अवगतम्। वस्तुतः इत्युक्ते एतत् कृत्रिमं किमपि न, तस्य पर्यायपदं झटिति मया न स्मर्यते। वस्तुतः इदानीं वास्तविक इन्फाक्ट् किं वदामः? मैडम इन्फैक्ट् इत्येव अर्थः अस्ति। तदेव तदेव आगच्छति अस्माकं। वस्तुतः वास्तविकं, वास्तव, वस्तुस्थितिः इति एव उच्यते तदर्थम्। अवगतम्। अस्तु, तर्हि धन्यवादः सर्वेभ्यः। नमस्कारः।